श्री शनि वज्र पंजर कवच श्री गणेशाय नमः। विनियोगः ओम अस्य श्री शनैश्चर वज्र पंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चरो देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वाङ्गे। ध्यान नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्रास्तकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम वशाद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वा मृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमरुत्तमम् कवचं देवतावासं वज्रपञ्जर संज्ञकम् शनैश्चर प्रीतिकरम् सर्वसौभाग्यदायकम्। ओम श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु सितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेर्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यं निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्री ब्रह्माण्ड पुराणे ब्रह्मनारद संवादे शनि वज्र पंजर कवचम् श्री शनिदेवार्पणमस्तु। श्री शनि वज्र पंजर कवचम् श्री गणेशाय नमः। विनियोगः ओम अस्य श्री शनैश्चर वज्र पंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चरो देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वाङ्गे। ध्यान नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्रास्तकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम वशाद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वा मृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमरुत्तमम् कवचं देवतावासं वज्रपञ्जर संज्ञकम् शनैश्चर प्रीतिकरम् सर्वसौभाग्यदायकम्। ओम श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु सितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेर्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यं निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। श्री ब्रह्माण्ड पुराणे ब्रह्मनारद संवादे शनि वज्र पंजर कवचम् श्री शनिदेवार्पणमस्तु। श्री शनि वज्र पंजर कवचम् श्री गणेशाय नमः। विनियोगः
ओम अस्य श्री शनैश्चर वज्र पंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चरो देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वाङ्गे ध्यान नीलाम्बरोलील वपुः किरीटी गृध्रस्थितस्त्रास्तकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा ममाशाद्वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वा मृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमरुत्तमम् कवचं देवतावासं वज्रपञ्जर संज्ञकम् शनैश्चर प्रीतिकरम् सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु सितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेर्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यम् पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजनमद्वितीयस्थो मृत्युस्थानगतोऽपि वा करत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयके कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यं निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः श्री ब्रह्माण्ड पुराणे ब्रह्मनारद संवादे शनि वज्र पंजर कवचम् श्री शनिदेवार्पणमस्तु। श्री शनि वज्र पंजर कवचम् श्री गणेशाय नमः। विनियोगः ओम अस्य श्री शनैश्चर वज्र पंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चरो देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वाङ्गे ध्यान नीलाम्बरोलील वपुः किरीटी गृध्रस्थितस्त्रास्तकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा ममाशाद्वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वा मृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमरुत्तमम् कवचं देवतावासं वज्रपञ्जर संज्ञकम् शनैश्चर प्रीतिकरम् सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु सितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेर्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यम् पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजनमद्वितीयस्थो मृत्युस्थानगतोऽपि वा करत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयके कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यं निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः श्री ब्रह्माण्ड पुराणे ब्रह्मनारद संवादे शनि वज्र पंजर कवचम् श्री शनिदेवार्पणमस्तु। श्री शनि वज्र पंजर कवचम् श्री गणेशाय नमः। विनियोगः ओम अस्य श्री शनैश्चर वज्र पंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः
श्री शनैश्चरो देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वाङ्गे ध्यान नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्रास्तकरो धनुष्मान् चतुरभुजः सूर्यसुतः प्रसन्नः सदा मम वशाद्वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वा मृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमरुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चर प्रीतिकरम् सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठम् भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु सितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेर्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यम् पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजनमद्वितीयस्थो मृत्युस्थानगतोऽपि वा करत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयके कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितां दोषान् सर्वान्नाशयते प्रभुः श्री ब्रह्माण्ड पुराणे ब्रह्मनारद संवादे शनि वज्र पंजर कवचम् श्री शनिदेवार्पणमस्तु। श्री शनि वज्र पंजर कवचम् श्री गणेशाय नमः। विनियोगः ओम अस्य श्री शनैश्चर वज्र पंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चरो देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वाङ्गे ध्यान नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्रास्तकरो धनुष्मान् चतुरभुजः सूर्यसुतः प्रसन्नः सदा मम वशाद्वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वा मृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमरुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चर प्रीतिकरम् सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठम् भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु सितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेर्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यम् पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजनमद्वितीयस्थो मृत्युस्थानगतोऽपि वा करत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्मद्वितीयके कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितां दोषान् सर्वान्नाशयते प्रभुः श्री ब्रह्माण्ड पुराणे ब्रह्मनारद संवादे शनि वज्र पंजर कवचम् श्री शनिदेवार्पणमस्तु।